साकरातमोदकं सदा विमुक्तिसाधकं कलाधरावतं सकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं न ताशुभाशुनाशकन्न मामितं विनायकं न तेतरातिभीकरन्नवोदितार्कभास्वरन् न मत्सुरारि निर्जनन्नताधिकापदुत्तरं सुरेश्वरन्निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरन्तमाश्रये परात्परन्निरन्तरं समस्तलोकशङ्करन्निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्रमक्षरम् कृपाकरं क्षमाकरं मनस्करं मनस्करन्नमस्कृतान् नमस्करोमि भास्करम् अकेञ्च नातिमार्जनै चिरन्तनोक्तिभाजनम् पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणन्दनै जयादिभूषणम् कपोलदानवारणं भजे पुराणवारणं नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि तन्ततम् महागणेशपञ्चरत्नमादरेण योन्वहं हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां अरो सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्